नमो तस्से भगवतो अरहतो सम्मा सम्बुद्दस्से नमो तस्से भगवतो अरहतो सम्मा सम्बुद्दस्से नमो तस्से भगवतो अरहतो सम्मा सम्बुद्दस्से एवं मे सुतं एकं समयं भगवा सावत्र्यं विहरति जेतवने अनाथपिण्डिकस्यारामे अतको अन्यतरा देवता भिक्खन्ताय रत्थिया भिक्खन्तवन्ना केवलकप्पं जेतवनं उपादेत्वायेन भगवतेनुपसङ्कमित्वा भगवन्तं अभिवादित्वा एकमन्त्रं अट्टासि एकमन्त्रं पितृगोत्रा देवता भगवन्तं गाताय राज्यवासी बहुदेवा मनुष्या च मङ्गलानि अचिन्तयन्वापं प्रमाणा सुत्तानं ब्रूहि मङ्गलमुत्तमम् असेवना च बालानां पण्डितानां च सेवना पूजा च पूजनीयानाम् एतं मङ्गलमुत्तमम् पतिरूपदेशवासो च बुद्धे च कथपुण्यतात् सम्मापनिधि च एतं मङ्गलमुत्तमम् बहुसज्जं च शिक्वं च विनयो च सुशिक्षितो सुभाषिता च वाचा एतं मङ्गलमुत्तमम् मातापितो पट्टानं पुत्रदारस्य सङ्गो अनाकुला च कम्मन्ता एतं मङ्गलमुत्तमम् दानं च धम्मचर्या च ज्ञातकानं च सङ्गो वनवर्ज्यानि कर्माणि एतं मङ्गलमुत्तमम् आरति विरति पापा मद्यपाना च संयमो अपमादो च धम्मेषु एतं मङ्गलमुत्तमम् गारवो च निवातो च सन्तुष्टि च कृतज्ञता बालेन धम्मश्रवणम् एतं मङ्गलमुत्तमम् वन्ति च सोऽवचस्सता समनानं च दर्शनं बालेन धम्मसागच्छा एतं मङ्गलमुत्तमम् तपो च ब्रह्मचर्या च हरियसच्चानदर्शनं निब्बाणसच्चिक्रिया च एतं मङ्गलमुत्तमम् बुद्धस्य लोकधम्मे चित्तं यस्नकं गति अशोकं विरजं क्षेमं एतं मङ्गलमुत्तमम् एतादृशानि तत्त्वान् सब्बद्धमपराजिता सब्बद्धसुद्धिं गच्छन्ति तं तेषां मङ्गलमुत्तमं एतेन सत्यवद्येन होतु ते जयमङ्गलम् एतेन सत्यवद्येन होतु ते जयमङ्गलम् एतेन सत्यवद्येन होतु ते जयमङ्गलम्